पंद्रहवां अध्याय। अथ पंचोदशोध्याय। श्री भगवानुवाच। ऊर्ध्वमूलमधशाखं अश्वत्थं प्राहुरव्ययम् छन्दासि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्रोर्धं प्रसुता तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः। अधश्च मूला न्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमत्से हतथोपलभ्यते नान्तो न चादे न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् मसङ्गशस्त्रेण दृढेन चित्वा। तत् पदं तत्परिमार्गित्रव्यं यस्मिन् गता न निवर्तन्ति भूय। तमेव चाद्यं पुरुषं प्रबद्धे यतः प्रवृत्ति प्रसृता पुराणी। निर्माणमोहा जितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः। द्वन्द्वैर्विमुक्ताः सुखदुःखसौज्ञे गच्छन्त मूढाः परमं व्ययं तत्। न दद्भासयते सूर्यो न शशाङ्को न पावकः। यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। ममेवांशो जीवलोके जीवभूतः सनातन। मनःषष्ठाणीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यद्वाप्नोति यच्चाप्रुक्त्रा मतीश्वर। गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। श्रोत्रं चक्षुः च स्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनशाय विषयानुपसेवते। उत्क्रामन्तं सितं वापि भुञ्जनं वा गुणान्वितं। विमूढानानुपश्यन्ति पश्यन्ति ज्ञानुचक्षुषः। यतन्ते योगेन शयनं पश्यन्त्यात्मं नवस्थितम्। यतन्तो प्रकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यं गतं तेजो जगद्भासयतेऽखिलं। यचन्द्रमसि यच्चाग्नो तत्तेजो विद्धि मामकम्। गामाविश्यच भूतानि धारयाम्यहमोजसा। पुष्णामि चौषधि सर्वाः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्यं चतुर्विधम्। सर्वस्य चाहं हृदि सन्निविष्टो मतः स्मृतिर्ज्ञानमं पोहनं च। वेदेश सर्वैरहमेव वैद्यो वेदान्तकृद्वेदविदेव चाहम्। वामिमो पुरुषो लोके क्षरक्षाक्षरयैव च।
शरः सर्वाणि भूतानि कुटस्थोक्षर उच्यते। उत्तमः पुरुषस्त्वन्य परमार्मेत्युर्दारुतः यो लोकत्रयमावेश विभर्त्यव्यय ईश्वर। यस्मातोक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतस्मि लोके वेदे च प्रथितः पुरुषोत्तमम्। यो मामेवं सम्मूढो जानाति पुरुषोत्तमम्। स सर्वविद्भजाति मां सर्वभावेनं भारत। इति गृह्योत्तमं शास्त्रं वीदमुक्तभयानग। एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यस्य भारत। इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगे नाम पञ्चोदशोऽध्यायः। श्रीगोपालकृष्णमहाराज की जय।